श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अथ तृतीयोऽध्यायः। शौनक उवाच सूत महाभाग सर्वज्ञोऽसि महामते त्वत्प्रसादात् कृतार्थोऽहं पुनः पुनः इतिहासमिमं श्रुत्वा मनो मेऽतीव मोदते। अन्यामपि कथां शम्भोर्वद प्रेमविवर्धिनम् नामृतं पिबतां लोके मुक्तिः क्वापि सभाज्यते। शम्भोः कथासुधापानं प्रत्यक्षं मुक्तिदायकम्। धन्या धन्या कथा शम्भोस्त्वं धन्यो धन्य एव च। यदा कर्णनमात्रेण शिवलोकं व्रजेन्नरः। सूत उवाच शृणु शौनक वक्ष्यामि त्वदग्रे गुह्यमप्युत। यदस्त्वं शिवभक्तानाम् अग्रणीर्वेदवित्तमः। समुद्रनिकटे देशे ग्रामो बाष्कलसंज्ञकः। वसन्ति यत्र पापिष्ठा वेदधर्मोज्झिता जनाः। दुष्टा दुर्विषयात्मानो निर्देवाजिप्रवृत्तयः। ऋषिबलाः शस्त्रधराः परस्त्रीभोगिनः खलाः। ज्ञानवैराग्यसद्धर्मं न जानन्ति परं हिते। कुकथाश्रवणाढ्येषु निरताः पशुबुद्धयः। अन्ये वर्णाश्च कुटियः स्वधर्मविमुखा खलः। कुकर्म निरतां नित्यं सदा विषयिणश्च ते। स्त्रियः सर्वाश्च कुटिलाः स्वैरिण्या पापलालसः। बुद्धियोगविचारिण्यः सद्वृत्ताचारवर्जिताः। एवं कुजनसंवासे ग्रामे बाष्कलसंज्ञिते तत्रैको बिन्दुवो नाम विप्र आसीन्महाधमः। स दुरात्मा महापापी सुदारोपी कुमार्गगः। वैश्यापतिर्बभूवाथ कामाकुलितमानसः। स्वपत्नीं चञ्चुलां नाम हित्वा नित्यं सुधर्मिणीम्। रेमे स वैश्यया दुष्टः स्मरबाणप्रपीडितः। एवं कालो व्यतीयाय महस्तस्य कुकर्मिणः। सा स्वधर्मभयात् क्लेशा स्मरातापि च चञ्चुला। अथ तस्याङ्गना सापि प्ररूढा नवयौवना। अविश्रय्य स्मरावेशा स्वधर्माद्विररामः। जारेण सङ्गता रात्रौ रेमे पापेन गुप्ततः। पतिदृष्टिं वञ्चयित्वा भ्रष्टसत्त्वा कुमार्गगा। कदाचित्तां दुराचारं स्वपत्नीं चञ्चुलां मुने। जारेण सङ्गतां रात्रौ ददर्श स्मरविह्वलाम्। दृष्ट्वा तां दूषितां पत्नीं कुकर्मासक्तमानसाम्। जारेण सङ्गतां रात्रौ क्रोधादुद्रामवेगतः। तमागतं गृहे दुष्टमाज्ञाय विद्रुतं खलः। पलायितो द्रुतं जारो वेगतश्छद्मवान् स वै। अथ स बिन्दुकः पत्नीं गृहीत्वा सुदुराशयः। मुष्टिबन्धेन सन्तर्ज्य पुनः पुनरताडयत्। सा नारी ताडिता भर्त्रा चञ्चुला स्वैरिणी खला। कुपिता निर्भया प्राह स्वपतिं बिन्दुकं खलम्। चञ्चुलोवाच भवान् प्रतिदिनं कामं रमते वेश्यया बुधिः। मां विहाय स्वपत्नीं च युवतीं पतिसेविनीम्। रूपवत्या युवत्याश्च कामाकुलितचेतसः। विना पतिविहारं स्यात् कागतिर्मे भवान् वदेत्।
अहं महारूपवती नवयौवनविह्वला कथं सहे कामदुःखं तव सङ्गं विनार्कधिः। सूत उवाच इत्युक्तः स तया मूर्खो मूढधिर्ब्रह्मणोऽधमः। प्रोवाच बिन्दुगः पापी स्वधर्मविमुखः खलः। बिन्दुग उवाच सत्यमेतत्त्वयोक्तं हि कामव्याकुलचेतसा। हितं वक्ष्यामि तस्मात्ते शृणु कान्ते भयं त्यज। जारैर्विहर नित्यं त्वं चेतसा निर्भयेन वै। धनमाकर्षतेभ्यो हि दत्त्वा तेभ्यः परां रतिम्। तद्धनं देहि सर्वं मे वैश्या संसक्तचेतसः। महत्स्वार्थं भवेन्नूनं तवापि च ममापि च। सूत उवाच इति भर्तृवचः श्रुत्वा चञ्चुला तद्वधूश्च सा। तथेति भर्तृवचनं प्रति जग्राहरष्टधिः। कृत्वैवं समयं तौ वै दम्पती दुष्टमानसौ। कुकर्म निरतौ जातौ निर्भयेन कुचेतसा। एवं तयोस्तु दम्पत्योर्दुराचारप्रवृत्तयोः। महान् कालो व्यतीताय निष्फलो मूढचेतसोः। अथ विप्रः स कुमतिर्बिन्दुगो वृषलीपतिः। कालेन निधनं प्राप्तो जगाम नरकं खलः। भुक्त्वा नरकदुःखानि बहवहानि समूढधि। विद्ये भवत्पिशाचो हि गिरौ पापी भयङ्करः। मृते भर्तरि तस्मिन् वै दुराचारेऽथ बिन्दुगे। उवास स्वगृहे पुत्रेश्चिरकालं विमूढधिः। एवं विहरति जारैः सा नारी चञ्चुलाह्वया। आसीत् कामरता प्रीता किञ्चिदुत्क्रान्तयौवना। एकदा दैवयोगेन सम्प्राप्ते पुण्यपर्वणि सा नारी बन्धुभिः सार्धं गोकर्णं क्षेत्रमाययौ। प्रसङ्गात् सा तदा गत्वा कस्मिंश्चित् तीर्थपादसि। सस्नौ सामान्यतो यत्र तत्र बभ्रामबन्धुभिः। देवालयेऽथ कस्मिंश्चित् दैवज्ञमुखतः शुभाम्। शुश्राव सत्कथां शम्भो पुण्यां पौराणिकीं च सा। योषितां जारसक्तानां नरके यमकिङ्करः। सन्तप्तलोहपरिधं क्षिपन्ति स्मरमन्दिरे। इति पौराणिकेनोक्तां श्रुत्वा वैराग्यवर्धिनीं। कथामासीद्भयोद्विग्ना च कम्पे तत्र सा च वै। कथा समाप्तौ सा नारी निर्गतेषु जनेषु च। भीता रहसि तं प्राह शैवं संवाचकं द्विजम्। चञ्चुलोवाच ब्रह्मन् त्वं शृण्वसद्वृत्तमजानन्त्या स्वधर्मकम्। श्रुत्वा मामुद्धर स्वामिन् कृपां कृत्वा तुलामपि। चरितं सुल्बणं पापं मया मूढधिया प्रभो। नीतं पुंश्चल्यतः सर्वं यौवनं मदनान्धया। श्रुत्वेदं वचनं तेद्य वैराग्यरसजृम्भितम्। जाता महाभया साहं सकम्पात्तवियोगिका। धिन्मां मूढधियं पापं काममोहितचेतसं। निन्द्यां सुरविषयासक्तां विमुखीं हि स्वधर्मतः। यदल्पस्य सुखस्यार्थे स्वकार्यस्य विनाशिनीम्। महापापं कृतं घोरमजानन्त्यातिकष्टदम्। यास्यामि दुर्गतिं कां घोरां हा कष्टदायिनीम्। कोऽज्ञो यास्यति मां तत्र कुमार्गरतमानसां। मरणे यमदूतांस्तान् कथं द्रक्ष्ये भयङ्करान्। कथं पाशैर्बलात्कण्ठे बध्यमानाधृतिं लभे। कथं सहिष्ये नरके खण्डशो देहकृन्तनम्। यातनां तत्र महतीं दुःखदां च विशेषतः। दिवा चेष्टामिन्द्रियाणां कथं प्राप्स्यामि शोचति।
रात्रौ कथं लभिष्येऽहं निद्रां दुःखपरिप्लुता आहतास्मि च दग्धास्मि विदीर्णाहृदयास्मि च सर्वथाहं विनष्टास्मि पापिनी सर्वथाप्यहम् आविधे मां महापापे दत्त्वा शुष्यैर्मुषिं हठात् अपैति यत्स्वधर्माद्वै सर्वसौख्यकरादहो शूलप्रोतस्य शैलाग्रात् पततस्तुङ्गतो द्विज यदुःखं देहिनो घोरं तस्मात् कोटिगुणं मम अश्वमेधशतं कृत्वा गङ्गां स्नात्वा शतं समः न शुद्धिर्जायते प्रायो मत्पापस्य गरीयसः किं करोमि क्व गच्छामि किं वा शरणमाश्रये कस्त्रायते मां लोकेऽस्मिन् पतन्तीं नरकार्णवे त्वमेव मे गुरुर्ब्रह्मस्त्वं माता त्वं पितासि च उद्धरोद्धर मां दीनां त्वामेव शरणं गताम् सूत उवाच इति सञ्जातनिर्वेदां पतितां चरणद्वये उत्थाप्य कृपया धीमान् बभाषे ब्रह्मणः सहि इति श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये चञ्चुला वैराग्यवर्णनं नाम तृतीयोऽध्यायः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते।